महसति एवं मे सुतम् एकं समयं भगवत् कुरु सुरति कं मासधम्मनामकुरूनं निगम तत्र कौ भगवा भिक्खु वामन्ते शि भिक्खवति भदन्ते इति ते भिक्खु भगवतो पच भगवा एतदभूच एकायनो अयं भिक्खवे सत्तानं सत्तानङ्गशुद्ध्या शोकपरिदेवानङ् समतिगमाय दुःखदो मनस्सानङ्गत्थङ्गमाय न्यायस्य अधिगमाय निब्राणस्य सच्चिकिर्याय यदिदं चारौ सति पठान् कथमे चतारो इद भिक्खवे भिक्खु काये कायानुपश्ये विहरति आतापि सम्प्रजानु सतीम विनय्य लोकेयभिज्ज्ञातो मनः सन् वेदना सुवेदनानुपश्ये विहरति आतापी सम्पजानु सतीमा मनस्सं चित्ते चित्तानुपश्ये विहरति आतापि सम्पजानु सतीमा विनय्यलोकेऽभिज्जादो मनस्सं धम्मे सुधम्मानुपश्ये विहरति आतापी सम्भ जानु सतीमा विनय्यलोकेऽभिज्जा मनस्सं मनस्सन् आनापानपब्बं कथञ्जपन भिक्कवे भिक्खु काये कायानुपश्ये विहरति इध भिक्कवे भिक्खु अरण्यगतो वा रुक्खमूलगतो वा शून्यागारगतो वा निशीदति पल्लङ्कङ्गाभुजित्वा उजुङ्कायङ्पणिधाय परिमुखं सतिम् उपठित्वा सुसतो वै ससति सतु वैपःसति दीघवा अस्सस्सन्तु दीर्घङ्गः सस्सामीति भजानाति दीघङ्गवा पश्च सन्तु दीर्घङ्गस्सामीति भजानाति रस्संगवा अस्सस्सन्तु रस्सङ्गः सस्सामीति भजानाति रस्संग वा पः सस्सन्तु रस्सं पः सस्सामीति भजानाति सब्दकायपटिसंवेदि यः सस्यसामीति सिखति सभ्यकाय पटिसंवेदि पश्यस्य सामी तिषति पसं भयङ्काय सङ्घारङ्गस्सस्य सिक्खति तिषेखति पसं भयङ्काय सङ्घारं चय्यथापि भिक्खवे दःखो भमकारो वा भमकारन्ते वा सी वा दीर्घङ्ग वा अञ्छन्तु दीर्घङ्गञ्छामीति पजानाति रस्सङ्ग वा अञ्छन्तु रस्सङ्गामीति पजानाति एवमेव खु भिक्खवे भिक्खु दीर्घङ्ग वा अस्सस्सन्तु दीर्घङ्गस्सस्सामीति पजानाति दिगङ्ग वा पश्यसन्तु दी गङ्ग पश्चामीति भजानाति हस्सं वा अस्सस्सन्तु रस्सङ्गः सस्सामीति भजानाति रस्संग वा पश्यस्सन्तु रस्सं भजानाति सभ्यकाय पटिसंवेदि अस्य सामीति सिख्यति सभ्यकाय पटिसंवेदि पश्यस्य सामीति सिख्यति पसं भयङ्काय शङ्खारङ्गस्य सामी तिक्षति पसं भयङ्काय शङ्खारङ्गपशस्य सामी इति अध्यतङ्गवाकायेकायानुपस्यी बिहरति बहिद्धा वाकायेकायानुपश्ये बिहरति अध्यत्त बहिद्धा वा कायेकायानुपस्यी बिहरति समुदै धं मानुपस्यैवा कायस्मिं बिहरति वैधं मानुपस्यैवा कायस्मिं बिहरति समुदये वैधं मानुपस्यैवा कायस्मिं बिहरति अत्तिकायोतिवापनस्सति पच्चुपठिता होति यावदेव ज्ञानमत्त्वाय पटिस्सति मत्ताय अनिश्चितौ च बिहरति न च उपादीयति एवं बिखु भिक्खवे भिक्खु काये कायानुपश्यी बिहरति इरियापथ पुनजपरं भिक्खवे भिक्खु गच्छन्तो वा गच्छामीति पजानाति स्थितो वा थितो मीति पजानाति निषिन्नो वा निषिन्नोमीतिपजानाति शयानो वा शयानोमीतिपजानाति यथा यथा वा पनस्य पणिहितो हूति तथा तथा न नङ्पजानाति इति अद्यत्तङ्गवाकाये कायानुपश्यी विहरति बहिद्धा वा एकायानुपश्ये विहरति अजत्त वा का एकायानुपश्ये विहरति समुदये धम् मानुपश्यैवा विहरति वै धम् मानुपश्यैवा कायस्मिं विहरति समुदये वै धम् वा कायस्मिं विहरति अत्थिकायूति वा पनश्च सती पत्युपत्थिताहौति यावदेव ज्ञानमत्ताय पठिषति मत्ताय अनिश्चित बिहरती न चय किंच लोके उपादीयति एवं भिखो भिखवे भिखु काय कायानुपस्सी बिहरति संपजान पब्बं पुनच परं भिखवे भिखु अभिक्कंते पटिक्कंते संपजानकारी कारी होति आलोकिते विलोकिते संपजानकारी होती समिंजते पसारिते संपजानकारी होती धारणे संपजानकारी होती असिते पीते खाईते सायि संपजानकारी होती संपजानकारी होती गते ठिते सुत् जागरीते भाईते भासिते भाव संपजानकारी होती इति अध्यतङ्गवाकाये कायानुपश्यी विहरति बहिद्धा वा एकायानुपश्यी विहरति अध्यत्त बहिद्धा विहरति समुदै धम् मानुपश्यैवा विहरति वै धम्मानुपश्यैवा कायस्मिं विहरति समुदये वै धम्मानुपश्यैवा कायस्मिं विहरति अत्थिकायोति वा पनश्च सती पत्युपठिता होति यावत् ैव ज्ञानमत्ताय पटिषति मत्ताय अनिश्चितौ च विहरति न च किञ्चि लोके उपादीयति एवम् बिखु भिक्खवे भिखु काये कायानुपश्यी विहरति

तचो मनसं नारु अट्टि अट्ठिमिञ्जं वक्कं हृदयं यकनं किलोमकं पिहकं पप्पासङ्गगुणं उदर्यं करीशं पित्तं सेम्मं पुब्बु लोहितं सेदु मेदु वस्सु वसा खेलु सिंहानिका लसिका मुत्तय्यथापि भिक्खवे उवतु मुखापुतूलीपुरा नानाविहितस्य धन्यस्य सैय्यथितं शालीनङ्गीहीनङ्गमुग्गानङ्गमासा नंग तिला नंग तमे नंग चक्षुमा पुरिशु मुन्चित्वा पच्च विख्यय इमे शाली इमे इमेतिला इमेतंडुलाति मुग्ग इमे माशा इमे तिला इमे तंडुलाति एवमेव खो भिक्खवे भिक्खु इममेव कायं उद्धंग अधोके समत्थका तच पर्यंतं पूरंग नानप्पकारस्य ऐ सुचिनो पच्च विख्यति अत्थि इमस्मिन् काये केशा लोमा इति अध्यत्तवा काये कायानुपश्ये विहरति बहिद्धा वा का एकायानुपश्ये विहरति अध्यत्त बहिद्धा वा का एकायानुपश्यी विहरति समुदै धम् मानुपश्यैवा कायस्मिं विहरति वैधम् मानुपश्यैवा कायस्मिं बिहरति समुदये विहरति मानुपश्यैवा कायस्मिं बिहरति मत्तिकायोति वा पनः सती यावदेव ज्ञानमत्ताय पटिस्सति मत्ताय अनिश्चितौ च बिहरति न च किञ्चिदोके उपादीयति एवम्पिखौ भिक्खवे भिक्खु काये कायानुपश्यी धातु मनसि कारपब्बं पुनजपरं भिक्खवे भिक्खु इममेव कायं यथा ठितं यथा पणिहितं धातुसोपच्य भिक्खति अत्थि इमस्मिन् काये पथवी धातु आपो धातु तेजो धातु वायो धातूति सय्यथापि भिक्खवे तःखो गो दःखो गोघातको वा गो घातकन्ते वाहसि वा गाविं वधित्वा चतुर्महापथे बिलसो विभजित्वा निषिन्नो अस् एवमेव खो भिक्खवे भिक्खु इममेव कायं यथा ठितं धातुसो पणिहितं धातुसोपच्यभिक्खति अत्थि इमस्मिन् काये पथवी धातु आपो धातु तेजो धातु वायो धातूति इति अध्यत्तवा काये विहरति

ति न च किञ्चि लोके उपादीयति एवम् बिखौ भिक्खवे भिक्खु काये कायानुपश्यी विहरति नवशिवतिकपब्बं पुनजपरङ्गिक्घवे भिघ्रूशय्यथापि पश्येय्य शरीरं शिवतिकाय छड्डितम् एकाहमतङ्ग वा द्विहमतङ्ग उद्धमातकं विनीलकं विपुब्बकजातं सु इममेव कायङ् उपसंहरति अयं पिखो कायौ एवं धम्मौ एवं भावी एवङ्गनतीतूति इति अध्यतङ्ग वा विहरति बहिद्धा वा काये विहरति अध्यत्त विहरति समुदै धम् विहरति वै धम् मानुपश्यैवा कायस्मिं विहरति समुदये वै विहरति अत्थिकायूदिव पनस्सती पत्युपठिता यावदेव ज्ञानमत्ताय पठिसति मत्ताय अनिश्चितो च न च किञ्चि लोके उपादीयति एवं बिखु भिक्खवे भिक्खु काये कायानुपश्ये बिहरति पुनश्च परं भिक्खवे भिक्खु सय्यथापि शरीरं शरीरम् शिवतिकाय छितम् काके हि वा खज्यमानं कुललेहि वा खज्यमानं गिज्झेहि वा खज्यमानं कङ्केहि वा खज्यमानं सुनखैः वा खज्यमानं भज्ञैः वा खज्यमानं दीपीः वा खज्यमानं सिङ्गालेहि वा खज्यमानं विविधेहि वा पाणकजातेः खज्यमानं सु इममेव कायङ्गपसंहरति अयं विघो कायौ एवं धम्मौ एवं भावि

पटिषति मत्ताय अनिश्चितौ च विहरति न च किञ्चि लोके उपादीयति एवं पिखु भिक्खभे भिक्खु कायैकायानुपश्ये विहरति पुनश्च परं भिक्खवे भिक्खु शय्यथापि पश्येय्य शरीरं काय छड्डितम् अट्ठिकसङ्खलिकं समंसलोहितं नारुसम्बन्धम् अत्थिकसङ्खलिकं निमन्सलोहितमखितं नारुसम्बन्धम् अत्थिकसङ्खलिकम् अपगतमंसलोहितं लोहितं नारुसम्बन्धम् अट्ठिकानि अपगतसम्बन्धानि दिशा विदिशाभिक्षित्तानि अन्येन हत्थत्तिकम् अन्येन पादत्थिकम् अन्येन गोम्फत्थिकम् अन्येन जङ्गत्थिकम् अन्येन ऊरुत्थिकम् अन्येन कटित्थिकम् अन्येन फाशुकत्थिकम् अन्येन पिट्ठित्थिकम् अन्येन खन्दत्थिकम् अन्येन गीवत्थिकम् अन्येन हनुकत्थिकम् अन्येन दन्तत्थिकम् अन्येन सीसकटाहं सो इममेव कायङ् उपसंहरति अयम् ये अयम् विखो काये एवं धम्मौ एवं भावि एवङ्गनतीतो इति अजत्तङ्गवा काये कायानुपश्ये विहरति बहिद्ध वा कायै कायानुपश्ये विहरति अध्यत्त बहिद्ध वा कायै कायानुपश्ये विहरति समुदै धम् मानुपस्यैवा कायस्मिं विहरति वै धम् मानुपस्यैवा कायस्मिं विहरति समुदये वै धम् मानुपस्यैवा कायस्मिन् अत्तिकायौति वा पुनः सती पच्युपठिताहौति यावदेव ज्ञानमत्त्वाय परिसति मत्वाय अनिश्चितौ च विहरति न च किञ्चि लोके उपादीयति एवम्पिखौ भिक्खवे भिक्खु काये कायानुपश्ये विहरति

एवं भावि एवं अनतितूतीति इति अध्यत्तङ्गकायेकायानुपश्ये विहरति वैद्धा वा कायेकायानुपश्यी विहरति अध्यत्त बहिद्धा वा कायिकायानुपश्यी विहरति समुदै धम्मानुपस्यैवा कायस्मिं विहरति वैधम्मानुपस्यैवा कायस्मिं विहरति समुदये विहरति अत्थिकायौति वा पनस्सती पच्युपठिता हौति यावदेव ज्ञानमत्त्वाय पठिस्सति मत्त्वाय निश्चितौ च विहरति न च किञ्चि लोके उपादीयति एवम्पि खु भिक्खवी भिक्खु काया कायैकायानुपश्ये बिहरति वेदनानुपश्यन् कथञ्चपन विक्खवे भिक्खु वेदनासु वेदनानुपश्येभिहरति इद भिक्खभे भिक्खु सुखं वा वेदनं वेदयमानो सुखं वेदनं वेदयामीति पजानाति दुःखं वा वेदनं वेदयमानो दुःखं वेदनं वेदयामीति पजानाति अदुःखम सुखंगेदन मानो अदुखम सुखंग वेदन वेदयामी भजातींग सुखंग वेदन वेदयनो सा सामी संग सुखंग वेदन वेदयामी भजाती निरामि संग सुख वेदन वेदयनो निरामी संग सुख वेदन वेदयामी संग व सुख दुखंग वेदन वेदयनो मानो सामी संग दुखंग वेदन वेदयामी भजाना निरामि सङ्ग वा दुःखं वेदनं भजानाति सामि सङ्ग वा अदुःखं सुखं दुःखं सामि वेदनङ्ग वेदयामि वेदयामिति भजानाति निरामि दुःखं दुःखं सुखं वेदनङ्ग वेदयमानो निरामि सङ्गुःखं सुखं वेदयामि वेदयामीदि भजानाति इति अद्युत्तम् वेदना सुवेदनानुपश्ये विहरति बहिद्वा वा वेदना सुवेदनानुपस्ये विहरति अध्यत्त बहिद्वा वा वेदना सुवेदनानुपस्ये विहरति समुदयधम् मा नस्यैवा वेदना वैधम् मानुपस्यैवा वेदनासु विहरति समुदये वैधम् मानुपस्यैवा वेदनासु विहरति अथिवेदनाति वा पुनः सति पच्युपठिता होति यावदेव मत्त्वाय अनिश्चितो च विहरति न च किञ्चित् के उपादीयति एवं पिखो भिक्खवे भिक्खु वेदना सुवेदनानुपश्यहरति चित्तानुपश्यन् कतंजपन भिखे भिखु चि चिताखे भिखु सै रागंगवा सैरागंग सै रागँंगजा वीतरागंगवा चिंतंग वीतरागंग चित्त भजा स दुसंग चित सै दुसंग चिंदी भजाती वीत दो संघवा चिंतंग वीतदो संग चिंग स वीतमोहंग वा चित्तवीतमोहङ् चित्तंति भजानाति संखित्तंग चिंत संखित चित्तना विखितंग चिंत विखित्त चित्तना महग्गतंग चिंत महगतंग चित्तना ए महग्गतंग चिंतंग ए महगतंग चित्तना स उत्तरंग चितिंग स उत्तरंग चित दिप जाति अनुतरंग चिंतंग अनुतरंग चिंत जाति समातवा चिंत समात चितंतिपजाति असमाहितङ्ग वा चित्तङ्गतङ्गित्तप जानाति विमुत्त चित्तङ्गित्तन्तिपजानाति अविमुत्त चित्तङ्गत्तङ् चित्तन्तिपजानाति इति अज्जत्तं वा चित्ते चित्तानुपस्यै विहरति बहिद्धा वा चित्ते चित्तानुपस्यै विहरति अज्जत्त बहिद्धा वा चित्ते चित्तानुपस्यै विहरति समुदै धम् मानुपस्यै वा चित्तस्मिन् विहरति वैधम् ैवा चित्तस्मिन् विहरति समुदये वै धम्मानुपस्यैवा चित्तस्मिन् विहरति अत्यचित्तन्ति वा पनस्सति पच्युपठिता होति यावदेव ज्ञानमत्ताय पटिस्सति मत्ताय अनिश्चितौ च विहरति न च किञ्चि लोके उपादीयति एवं पिखौ भिक्खवे भिक्खु चित्ते चित्तानुपस्ये बिहरति धम्मानुपश्य न पब्बं कथं जपण भिख धम्मे

सन्तङ्ग वा अजत्तङ्व्यापादं अथ्य मेय अद्यत्तङ्व्यापादौ तिपजानाति असन्तं वा अद्यत्तङ्व्यापादं नथ्य मे अद्यत्तङ्व्यापादौ तिपजानाति यथा च अनुत्पन्नस्य व्यापादस्य उत्पादौ हूति तञ्जपजानाति यथा च उत्पन्नस्य व्यापादस्य पहानङ्गहौति तञ्जपजानाति यथा च पहीनस्य व्यापादस्य आयतिङनुप्पादौ हूति तञ्जपजानाति संतंग अज्जतंग थिनिमिद्धंग अथ्य मे अज्जतंग थिनिमिद्धंग दिप जहानाति ऐ संतंग अज्जतंग थिनिमिद्धंग नथ्य मे अज्जतंग थिनिमिद्धंग दिप जहानाति यथा च अनुपन्नस्य थिनिमिद्धस्य उत्पादो होति तं जपजानाति यथा च उत्पन्न सथ निमिदस्पहानंग होती तंज पति यथा च पहीन सथ निमिदस् आयति अनुत्पाद होती तंज पति संतंग अज्जत्त उद्धच्च कुक्कुच्च अथ्य मे अज्जत्त उद्धच्च कुक्कुच्च दिपजाति अय संतंग अज्जत्त उद्धच्च कुक्कुच्च नथ्य मे अज्जत्त उद्धच्च कुक्कुच्च दिपजाति यथा च अनुत्पन्न स उद्धच्च उत्पाद होती तंजप यथाच उत्पन्नस उधच्च कुक्कुचस् उत्पाद हूती तंजपजाति उपन्नस्स उधच् कुक्कुचस् पहानंग होती तंजपजा यथा च उधच कुक्कुचस् आयतिपादूति तंजपजा सतंगवा अज्त्तंग विचीक्ष अथि अजत्तंग विचिक्षातिपजाति ऐ सतंग अजत्तंग विचीछ न थ्य मे अध्यत्तङ्गविचिकिच्छातिपजानाति यथा च अनुत्पन्नाय विचिकिच्छाय उत्पादो हूति तञ्जपजानाति यथा च उत्पन्नाय विचिकिच्छाय पहाणङ्गहूति तञ्जपजानाति यथा च पहीनाय विचिक्किच्छाय आयतिङ् अनुप्पादो हूति तञ्जपजानाति इति अझत्तवाधं्येषु धंमानुपस्यी विहरति बहिद्दा वा धम्येषु धं मा अनुपस्यी विहरति अज्जत्त बहिद्दा वाधं मे विहरति समुदय धम्मानुपस्य वा धम्मेषु विहरति वै धम्मानुपस्य वा धम्मेषु विहरति समुदय वै धम्मानुपस्य वा धमेषु बिहरति अधिधम्माति वा पनस्सति पच्युपट्टिता होति यावदेव ज्ञानमत्ताय परिसति मत्ताय अनिश्चितौ च बिहरति न च किञ्चिदौके उपादीयति एवं बिखु बिक्खबी बिक्खु धम्मे सुदम्म अनुपश्ये विहरति पंचसु नीवरणेसु खंदपब्बं पुनजपरंग भिक्खवे भिक्खु धम्मे धम्म अनुपश्ये विहरति पंचसु उपादान खन्देसु कतं चपण भिक्खवे भिक्खु धम्मेसु धम्म अनुपश्ये विहरति पंचसु उपादान खन्देसु इद भिक्खवे भिक्खु इति रूपम् इति रूपस्य समुदयो इति रूपस्य अत्थङ्गमौ इति वेदना इति वेदनाय समुदयो इति वेदनाय अथङ्गमौ इति संज्ञा इति संज्ञाय समुदयो इति संज्ञाय अत्थङ्गमौ इति संहार इति संहाराणां समुदयो इति संहाराणाम् अत्थङ्गमौ इति विज्ञानङ् इति विज्ञानस्य समुदयो इति विज्ञानस्य अत्थङ्गमौति इति अजत्तङ्गम्यैषु धनुपस्यी विहरति बहिद्दा वा धं्येषु धनुपस्यी वि हरति अजत्त बहिद्दा वा धम्यैषु धनुपस्यी विहरति समुदये ध मा वा धं म्येषु विहरति वै धं मानुपस्यै वा धम्येषु विहरति समुदये वै धम् मानुपस्यै वा धम्येषु विहिरति अत्थिधं माति वा पनस्स सती पच्युपठिता यावदेव ज्ञानमत्ताय पटिसति मत्ताय अनिश्चितौ च विहरति न च किञ्चि लोके उपादीयति एवम्पिखौ भिक्खवे भिखु धम्म्ये सुधम्मानुपश्ये विहरति पञ्चसु उपादानखन्देषु आयतन् पुनश्च परङ्गभिक्खभे भिक्खु धम्येषु दम्मानुपश्ये विहरति छसु अध्यतिषु बाहिरेषु आयतनेषु कथञ्चपणभिक्खभे भिक्खु धम्येषु दम्मानुपश्ये विहरति छसु अध्यतिकबाहिरेषु आयतनेषु इदभिक्खभे भिक्खु चक्षुञ्जपजानाति रूपे जपजानाति यञ्च तदुभयं पटिच्च उत्पद्यति संयोजनं तं तञ्जपजानाति यथा च अनुत्पन्नस्य संयोजनस्य उत्पादो हौति तञ्जपजानाति यथा च उत्पन्नस्य संयोजनस्य तं पहानङ्गहौति तञ्जपजानाति यथा च पहीनस्य संयोजनस्य आयतिङ् अनुत्पादो हौति तञ्जपजानाति सौतं च पजानाति च चपजानाति यं च तदुभयङ्पटिच्च उत्पद्यति संयोजनं तं चपजानाति यथा च अनुत्पन्नस्य संयोजनस्य उत्पादो हूति तं च जानाति यथा च उत्पन्नस्य संयोजनस्य पहानङ्गहोति तं च पजानाति यथा च पहीनस्य संयोजनस्य आयतिङ् अनुप्पादो होति तं च जानाति घानतपजानाति गन्धे चपजानाति यं च तदुभयङ्पटिच्च उप्पद्यते संयोजनं तञ्जपजानाति यथा च अनुत्पन्नस्य संयोजनस्य उत्पादो हौति तञ्जपजानाति यथा च उत्पन्नस्य संयोजनस्य पहानग हौति तञ्जपजानाति यथा च पहीनस्य संयोजनस्य आयतिङनुप्पादौ हौति तञ्जपजानाति जिह्ं च पजानाति रसे च पजानाति यं च उपजति संयोजन तञ्च पजानति यथाच अनुপন্নस्य संयोजनस्य उपादो होती तञ्च पजानति यथाच उपन्नस्य संयोजनस्य पहानं होती तञ्च पजानति यथाच पहीनस्य संयोजनस्य आयति अनुपादो होती तञ्च पजानति कायञ्च पजानति भूतभेद पजानति यञ्च तद्वयङ्ग पटी च उपजति संयोजन तञ्च पजानति यथाच अनुপন্নस्य योजनात् सौपादो होती तं च प जानाति यथा च उत्पन्नस्य संयोजनस्य पहानं होती तं च प जानाति यथा च होती तं च प धम्मे च प जानाति यञ्च तदुभयंग पटी च उपद्यते संयोजनं तं च प होती तं च प जानाति यथा पहानङ्गहौति तञ्जपजानाति यथा च पहीनस्य संयोजनस् आयतिङनुपादौ हौति तञ्जपजानाति इति अध्यत्तङ्ग वा विहरति बहिद्वा वा धम्येषु धं विहरति अध्यत्त बहिद्वा वा धम्येषु धं विहरति समुदै धं मानुपस्यैवा धम्येषु विहिरति वै धम्मानुपस्यैवा धम्येषु विहिरति समुदये वै धम्मानुपस्यैवा धम्ये ति अथिधम्माति वा पनस्सति पच्युपठिता होति यावदेव ज्ञानमत्ताय परिसदि मत्ताय अनिश्चितौ च बिहरति न च किञ्चि के उपादीयति एवं भिक्खवे भिखु धम्म्येषु धम्मानुपश्ये विहरति छसु अध्यतिकबाहिरेषु आयतनेषु भोजंग पुनज परिखे भिखु धम्मेशु धम्मापश्य हरती सत्तु भोजंगु कथंजपन भिखे भिखु सत्तसु धम्माप्ये बिहर सत्तु भोजंगु सतंग अज्जंग सति श्य मे अज्जंग सति शंभुंग अयतंग अज्जतंग सति शंबो जंग नथ्य मेरी म्भो जङ्गौतिपजानाति यथा च अनुत्पन्नस्य सति शम्भो जङ्गस्स उत्पादो होति तञ्जपजानाति यथा च उत्पन्नस् सति शम्भोजङ्घस्य भावनाय पारिपूरीहोति तञ्जभजानाति सन्तङ्गत्तङ् धम्म विचय सम्भोजङ्घं अथ्य मे अजत्तङ् धम्म विचय शम्भोजङ्घौतिपजानाति अय सन्तङ्गवा अजत्तङ्ध विचय शम्भोजङ्घो नथ्य मे अजत्तङ् धम्म विजय पजानाति यथा च अनुपन्नस् धम्म विचय शम्भोजङ्घस्य उप्पादौ होति पजानाति यथा च उप धम्मपि च शम्भोजङ्घस्य भावनाय पारिपूरीभूति तञ्जपजानाति सन्तङ्ग वा अजत्तङ्रीयशम्भोजङ्गं अथ्य मे अजत्तङ्रीयशम्भो जङ्घौ दीपजानाति अय सन्तङ्ग वा अजत्तङ्रीयशम्भोजङ्गं नथ्य मे अजत्तङ्गिरीयशम्भो पजानाति यथा च अनुपन्न वीरिय संभोजंग उत्पाद होती तंज भजाति यथा च उत्पन्न वीरिय संभोजंग भावनाय पारिपूरी होती तंज पजाति संतंग वा अज्जत्ंग भीति संभोजंग अथ्य मे अज्जत्ंग भीति संभोजंग होती भजाति अय संतंग वा अज्जत्ंग भीति संभोजंग मे अज्जत्ंग भीति संभोजंग होती भजाति यथा च अनुपन्न जङ्घस्य उत्पादो होति तञ्च भजानाति यथा च उत्पन्नस्य पित् ीतिभो जङ्घस्य भावनाय पारिपूरी होति तञ्जपजानाति सन्तङ्गजत्तङ् पश्चि सम्भोजङ्घं अथ्य मे अजत्तङ् पस्सद्धि सम्भो जङ्घौति पजानाति अय सन्तङ्गत्तङ् पस्सद्धि सम्भोजङ्घं नथ्य मे अजत्तङ् पस्सद्धि सम्भो पजानाति यथा च अनुपन्नस् पशद्धि शम्भो जङ्घस्य उत्पादौ होति तञ्जपजानाति यथा च उत्पन्नस्य भावनाय पारिपूरीहूति तञ्जपजानाति अध्यत्तङ् समाधिशम्भोजङ्घं अथ्य मे अजत्तङ् समाधिशम्भोजङ्घोतिपजानाति अय सन्तङ्गत्तङ् समाधिशम्भोजङ्घं नथ्य मे अजत्तङ् समाधिशम्भोजङ्घोतिपजानाति यथा च अनुपन्नस्य समाधिसम्भोजङ्घस्य उत्पादो होति तञ्जपजानाति यथा च उत्पन्नस्य समाधिसम्भोजङ्घस्य भावनाय पारिपूरीहोति तञ्जपजानाति सन्तङ्ग वा अजत्तङ् उपेखा सम्भोजङ्घं अथ्यमे अजत्तङ् उपेखा सम्भोजङ्घौतिपजानाति अयसन्तङ्ग वा अजत्तङ्गुपेख्या सम्भोजङ्घं नथ्य मे अद्यत्तङ्गपेक्षा सम्भोजङ्घौतिपजानाति यथा च अनुपन्नस्य उपेक्षा शंभोजंघस उप्पादोती तंज भजाती यथा च उत्पन्न उपेक्षा शंभो जंघस भावनाय पारिपूरी होती तंज पजाती अझत्तवा धम्मेषुधम्मापस्ेरती वाधम्मुधम्माप्येहर बा अझत्त बिद्वा वाधम्मेषुधम्मापस्ेर बा सुदय धम्माप्येई वा धम्येषु भीहरती वह धम्मापस्ई वम्येषुबर समुदैव वै धम्मानुपस्यैव धम्मे सुहरति अत्थिधम्मातिव पुनस्सति पच्युपद्धिता होति यावदेव ज्ञानमत्ताय पठिषति मत्ताय अनिश्चितो च बिहरति न च किञ्चि के उपादीयति एवं बिखो बिखवे बिखु धम्मे सुधम्मा नुपस्से विहरति सत्तसु भोजंगेसु सु चतु सच्चपबंग पुनः परंग बिखवे बिखु बिख धम्मे सुधम्मा विहरति चतुसु अरिये सच्चे सु कतनचपने बिखवे बिखु धम्मे सुधम्मा विहरति चतुसु अरिये सच्चे इदभिखवे भिक्खु इदं दुःखन्ति यथाभूतं पजानाति अयं दुःखसमुदयोति यथाभूतं पजानाति अयं दुःखनिरोधोति यथाभूतं पजानाति अयं दुःखनिरोधगामिनी पटिपदाति यथाभूतं पजानाति दुःखसच्यं कथमञ्चभिखवे दुःखम् अरियसत्यं जातीपि दुःख जरापि दुःख

कतमाच चिखे जाति या ते संग सत्तानंग तमह तमहही सत्त जाति संजातिक्कती अभिनव खन्दाननग पात भाव आयतनान पटिलाभ अयंगबुच्चती भिखे जाति कतमा चिखवे जरा ते संगते सत्तानंग तमहि तमहि सत्तनिकाये जरा जीणता खंडीचंग पालीच्यंगल्तता आयुनो सङ्घानि इन्द्रियानङ्गपरिपाको अयङुच्यते भिक्खवे जर कतमं च भिक्खवे मरणं यङते शगते सङ्गसत्तानङ्ग तमः तमः सत्तनिकाय च्युति चवन्त भेदो अन्तर्धानं मच्चु मरणं कालकिर्या खन्दानङ्गभेदु कलेवरस्स निक्षेपो जीवितेन्द्रियसौपच्छेदु इदङ्गबुच्यते भिक्खवे मरणं कतमौ च भिक्खवे शोको यो खो भिखवे अन्तरन्यत्तरेण व्यसनेन समन्नागतस्य अन्यत्तन्यत्तरेण दुःखधम्मेन फुट्टस्य शोको शोचना शोचितत्तङ् अन्तौ शोको अन्तौ परिशोको अजङ्बुच्चते भिक्खवे शोको कतमौवे पिदे योखो भिखे अनयत्रण व्यसन में सहन्नागतस्रण दुखधमेन फुट्दस्य आदेव पिदे आदेन पिदेन आदेवी तत् पिदेवी तत् अयंगुच्यते भिखे कतमं कतम चिखे दुखं यंघो बिखे कायिक दुखं कायिकंसात कायसंहः सजं दुःखं एषातं भेदयतङ् इदङ्गुच्यते भिक्खवे दुःखं कथमं च भिक्खवे दोमनः सङ् यङ्घो भिक्खभे चेतसिकं दुःखं चेतसिकं एषातङ् मनो सम्फः सजं दुःखं एषातङ्गेदयतङ् इदं बुच्यते भिक्खवे दोमनः सङ् கதமச்சே உய யோ அயத்தர வியசன அந்யதம ஆயு உபயு ஆயி தயங்குச்சே உய கதமச்சி அப்பியை சம்போகோசே ஹுந்தி அனி அக்கந்த அமன रूपा सद्दा गन्धरसा फोटब्बा धम्मा धम्म वा पनश्च ते हुन्ति अनत्थकामा अहितकामा एफासुककामा अयोगखेमकामा या तेहि सद्धिङ्सङ्गतिसमागमौ समधानङ् मिश्रिभावु अयङुच्यते भिक्खवे अप्ययैः सम्पयोगो दुःखो कतमौ च भिक्खवेऽप्यैहि विप्पयोगो दुःखो इदयस्य ते हुन्ति इट्ठ कन्त मनाप रूप सद्ध, गन्ध रस फोटब्बा धम्मा ये वापनस्स ते हुन्ति हितकाम, हितकामा फासुककामा हित योगखेमकामाता वा पिता वा भाता वा भगिनी वा मित्ता वा अमच्चा वा वा या ते सद्धि असंगति असमगम असमधान अमिस्सी भाव अयंगुच्चति ही विप्रयोगो दुखो कतमं भिखे यंपी इच्छंग न लभती तम भी दुख जातिधन भिखे सत्तान इेच्छा अहो अहोबतमयं न जातिधम्मा अस्मय न चौ जाति आगछे नंघोपनेतछापत्वभ्यं इदम्पि यम्पि इच्छङ् न लभति तम्पि दुःखं जरा धम्मानङ्गिक्खभे सत्तानङ्ग एवङ्गच्छा उपज्यति अहो वतमयं न जराधम्मा अस्सामे न चैवत नो जरा, जरा आगच्छैयाति न कोपनीत इच्छाय पत्तव्यम् इदं पि यम्पि इच्छङ् न लभति तंपि दुःखं व्याधिधम्मानङ्गिक्खभि सन्तानङ्ग इच्छा उपज्यति अहोवतमयं न व्याधिधम्मा अस्सामे न चैव तनो व्याधि आगच्छय्याति न कोपनीतङिच्छाय पत्तव्यम् इदं पि यम्पि इच्छङ् न लभति तम्पि दुःखं मरणधम्मा न भिक्खभि सत्तानङ्ग एवङ्गच्छा उपज्यति अहोवतमयङ् न मरणधम्मा अस्साम न चैव त नो मरणम् न कोपनेतङ्गिच्छायपत्तव्यङ् इदं पियम्पि इच्छङ् न लभति तंपि दुःखं शोकपरिदेव दुःखदो मनस्सुपायास धम्मानङ्गिक्खवे सत्तानङ्ग एवङ्गच्छाउपज्यति अहो बतमयं न शोकपरिदेव दुःखदो मनस्सानुपायासुधम्मासा मे न चैवतनो शोकपरिदेव दुःखदो मनस्सुपायास धम्मा आगच्छेयुन्ति न कोपनेतङिच्छाय पत्तम् इदं पि यम्पि इच्छं न लभते तंपि दुःखं कतमे च भिक्खवे सङ्ख्यत्यै न पञ्चुपादानखन्द दुःख शयतितं रूपोपादानखन्दु खंदु संयुपादान खंदु संघार उपादान खंदु विज्ञान उपादान खंदु इमे बुच्चंति भिक्खवे संकिते न पंचुपादान खंदा दुखा इदं बुच्चति भिक्खवे दुखं अरिय सच्चं समुदय सच्चं कतमं च भिक्खवे दुख समुदय अरिय, सच्च, अरिय सच्चं यायं तनहा पौनुभविका नंदी राग सहगता तत्र तत्र अभिनंदनि शय्यथितं कामतनह भवतनह विभवतनह साखूपणेसा भिक्खवे तनह कत्थ उपजमान उपजति कत्थ निविषमान निविषति यंगलोके लोके पेय रूपं इत्थे सात रूपं एथे सातनह उपजमान उपजति एथ निविषमान निविषति किंचि लोके पेय कंग लोके पीय रूपं सात रूपं इथै सातनः उपजमान उपजति इथनि विसमान निविशति सौतंग लोके घनग लोके जीव लोके कायो लोके मनो लोके पीय रूपं सात रूपं इथै सातनः उपजमान उपजति इथनि विसमान निविशति रूप लोके सद्ध लोके गंध लोके रस रूपं सात रूपं इत्थै सातनः उपज्यमान उपज्यति इत्थनिविशमान निविशति चक्षुविज्ञानलोके सोतविज्ञानलोके घानविज्ञानलोके जिह्वाविज्ञानलोके कायविज्ञानलोके मनोविज्ञानलोके पियरूपं सातरूपं इत्थै सातनः उपज्यमान उपज्यति इत्थनिविशमान निविशति चक्षुसम्पस्यो लोके सोतसम्पस्यो लोके घानसम्पस्यो लोके जिह्वा संभस्सो लोके काय संभस्सो लोके मनो संभस्सो लोके पिय रूपं सात रूपं इत्थे सातनः उपज्यमाना उपज्यति इत्थे निविशमाना निविशति चक्कु संभस्सजा वेदना लोके सोत संभस्सजा वेदना लोके घान संभस्सजा वेदना लोके जिह्वा संभस्सजा वेदना लोके काय संभस्सजा वेदना लोके मनो संभस्सजा वेदना लोके पिय रूपं यत्थै सा तनः उपज्यमाना उपद्यति एत्थनिविसमाना निविशति रूपसंज्ञालोके शब्दसंज्ञालोके गन्धसंन्यालोके रससंज्ञालोके फोटब्बसंज्ञालोके धम्मसंज्ञालोके पियरूपं सातरूपङ्थै सा तनः उपज्यमाना उपज्यति इत्थनि विषमाना निवसति रूपचेतना लोके सद्दसञ्चेतना लोके गन्धसंचेतना लोके रसञ्चेतना लोके लो रस लो फोटब्ब लोके धम्म संचेतना लोके पिय रूप सात तो रूप इथे सातन उपज्यम उपज्यति इथ निविशम निविशति रूपतन लोके सद्दतन लोके गंधतन लोके रसतन लोके फोटब्बतन लोके धम्मतन लोके पिय रूप सात रूप इथे सातन उपज्यम उपज्यति इथ निविशम निवशति रूपवितको लोके सद्द तो वितक कोलो के गंध वितक कोलो के रस वितक कोलो के फोटब्ब वितक कोलो के धम्म वितक कोलो के पिय सात रूपं इत्थे सातनः उपज्यमाना उपज्यति इत्थं निविशमाना निविशति रूप विचारो लोके सद्ध विचारो लोके गंध विचारो लोके रस विचारो लोके फोटब्ब विचारो लोके धम्म विचारो लोके तरूपङ्थै सा तणहाति इत्थनिविशमाना निविशति इदङ्गदयङ् निरोधसच्च कथमञ्च भिक्खवे दुःखनिरोदं अर्यसच्चं योतस्सा एव तणहाय अशेष विरागनिरोधौ चागौ मुत्ति अनालयौ शखोपननेनसा भिखे तन कत्थ पहयम पहय्यति कत्थ निध्यमनाझति यंगलोके पेयप सासात इत्थ सा तनहापहय पहय्यतीथ निध्यम्य किंचि लोके पेयप सासात चखुलोके पेयप सासातप इत्थ सा तणहा सोतंगलोके घानगलोके के कायोलोके मनोलोके कायोलों के रूपं सात रूपं इत्थे सातन हापहिया माना पहियति इत्थनिरुज्जमाना निरुज्जति रूपालों के सद्दालों के गंधालों के रसालों के इत्थे सातन पहियमाना पहियति इत्थ इत्थनिरुज्जमाना निरुज्जति चक्कुव सोतविज्ञानलोके घानविज्ञानलोके जिह्वाविज्ञानलोके कायविज्ञानलोके मनोविज्ञानलोके पियरूपं सातरूपं यत्थै सातनः पह्यमानापहीयति यत्थनिरुध्यमाना निरुध्यति चक्कु संभस्सो लोके सोत संभस्सो लोके घान संभस्सो लोके जिह्वा संभस्सो लोके काय संभस्सो लोके मनो संभस्सो लोके पिय रूपं सात रूपं इत्थे सातनः पहीयमाना पहियति इत्थ निरुज्यमाना निरुज्यति चक्षु संपस्सजा वेदना सोत संपस्सजा वेदना घान संपस्सजा वेदना लोके जिह्वा संपस्सजा वेदना लोके काय संपस्सजा वेदना मनो संपस्सजा वेदना लोके पे रूपं सात रूपं इत्थे सातनः पहीयमाना पहीयति इत्थ निरुज्यमाना निरुज्यति रूप संज्ञा लोके सद्द संज्ञा लोके गंध संज्ञा लो रस संज्ञा लोके फोटब्ब संज्ञा लोके धम्म संज्ञा पिय रूपं सात रूपं इत्थे सातन पहियमाना पहियति इत्थ निरुज्यमाना निरुज्यति रूप संचेतन लोके सद्द संचेतन लोके गंध संचेतन लोके रस संचेतन लोके फोटब्ब संचेतन लोके धम्म संचेतन लोके पिय रूपं सात रूपं इत्थे सातन पहियमाना पहियति इत्थ निरुज्यमाना मन निरुति रूपतन लोके सद्दतन लोके गंधतन लोके रसतन लोके फोटब्बतन लोके धम्मतन लोके पेयूपंग सातूपंग इत्थे सातन पहीयम पहीयति इत्थ निरुम रूप वितको लोके सद्द वितको लोके गंध वितको लोके रस वितको लोके फोटब्ब वितको लोके धम्म वितको लोके पेय पहिय रूप सात रूप इत्थे सातन पहियमाना पहीयति इत्थ निरुज्यमाना निरुज्यति रूप विचारो लोके सद्द लोके गंध विचारो लोके रस विचारो लोके पोटब्ब लोके धम्म विचारो लोके पिय रूपं रूपं इत्थे सातन पहियमाना पहीयति इत्थ निरुज्यमाना निरुज्यति इदं उच्यते भिक्खवे दुःख निरोधं मग्गसच्चं सच्चं कतमंज भिक्खवे दुख निरोधगामिनी सच्चं अजमेव अरियु अठंगिकु मग्गु सेयतितं सम्मा दिट्ठि सम्मा संकप्पु सम्मा वाच सम्मासति सम्मासमाधि सम्मा आजीवु यंखु भायामु सम्मा दुख समुदय ज्ञान दुख निरोधे ज्ञान दुख निरोधगा पटिपदाय ज्ञान अयंग उच्चते भिखवे सम्मादिठि कतम उच भिखवे सम्मा संकप्प नेकम्म संकप्प अव्यपाद संकप्प अविहिंसा अयंग उच्चते भिखवे सम्मा तर... संकप्प कतमाच भिखवे सम्मा मूसा बाधा वीरमणि पिशुणाय वाचाय वीरमणि फरुषाय वाचाय वीरमणि संपलाप वीरमणि अयंग उच्चती भिखवे सम्मा वाच कतम उच भिखवे सम्मा कमंत पाणाति पाता वीरमणि अदिन्नादान वीरमणि कामेशु मिच्छाचार वीरमणि अयंग उच्चती भिखवे सम्मा कमंत कतम उच भिखवे सम्मा आजीव इत भिखवे अरियसावको मिच्छा आजीव पहाय सम्मा आजीवेन जीवितं कपेति अयङ्बुच्यति भिक्खवे सम्मा आजीवु कतमौ च भिक्खभे सम्मा वायामु एतविक्खवे विक्खू अनुपन्नानां पापकानं ऐकुसलानं धम्मानां अनुपादाय छंदंग जनेति वायमति विरियंग आरबति चित्तं पग्घाति पदहति उपपन्नानां पापकानं ऐकुसलानं धम्मानां पहाणाय छंदंग जनेति वायमति विरियंग आरबति चित्तं पघणाति पदहति अनुपन्नानां कुसलानं धम्मानां उपादाय छंदंग जनेति वायमति बिरियं आरबति चित्तं पग्घणाति दहति उत्पन्नानं कुशलानं धम्मानं ठितिय अस्समु असमुत्साय भियो भावाय विपुल्लाय भावनाय पारिपूर्या छन्दङ्ग जनेति वायमति वीर्यङ्ग आरभति चित्तङ्ग पग्णाति पदहति इवंग वच्चति भिक्खवे सम्मा वायामु कतमाच भिक्खवे सम्मा सति इद भिक्खवे भिक्खु काये कायानु पश्ची आतापि संबजानु सति मा विनय्य लोके अभिज्ञा दो मनस्सं वेदना सु वेदनानु आतापि संबजानु आता संबजान। सति मा विनय्य लोके अभिज्ञा दो मनस्सं चित्ते चित्तानु पश्ची आतापि संबजानु सति मा लोके अभिज्ञा दो मनस्स धम्मेषु धम्मानुपश्ये बिहरति आतापि सम्पजानु सती मा विनय्य लोके अभिज्ञातो मनस्सङ् अयङुच्यते भिक्खभे सम्मा सति कथमौच भिक्खभे सम्मा समाधि इद भिक्खवे भिक्खु विविच्चेयकामेहि विविच्च अकुशलैः धम्मेः स वितक् स विवेकज प्रीतिसुखं उपसंपद्य विहरति वितक्क विचारानं भूपसम अध्यंग सम्पसादनं चेतसो एकोदिभावं अवितक्कं अविचारं समादिजं पीतिसुखं द्वितीयं जानङ् उपसम्पद्य विहरति प्रीतिया च विरागा उपेक्षकौ च विहरति सतौ च सुखं च कायेन पटिसंवेदति यञ्च अर्या आचिङ्खति उपेक्षकौ सतिमा सुखविहारि

इति अजत्तङ्ग वा धम्यैषु विहरति बहिद्दा वा धम्यैषु विहरति अज्झत्त बहिद्दा वा धम्यैषुधम्मानुपस्यी विहिरति समुदै धम्मानुपस्ये विहरति वै धम्मानुपस्यै वा धंमेषु बिहरति समुदै वै धम्मानुपस्यै वा धम्मेषु बिहिरति अत्थिधम् माति वा पनस्सति पच्चुपठिता हूति यावदेव ज्ञानमत्ताय पठिस्सतिमत्ताय निश्चितौ च बिहरति न च किञ्चिदोके उपादीयते एवं पिखो भिक्खवे भिक्खु धम्मेषु धम्मानुपस्यी विहरति चतुषु अर्यसच्चेषु सति पठा न भावनानि यो हि कौचि

तिठंत बिखवे सत्तमासानी यो ही कोच बिखवे इमे चत्तारो सदी पट्ठाने एवं भावे ये छह मासानी पंच मासानी चत्तारी मासानी तीनी मासानी द्वे मासानी एकंग मासं अध्यमासं तिठतु भिक्खवे अड्ढमासु यो हि कोचि भिक्खवे इमे चत्तारो सति एवं भावेय सत्ताहं तस्य दिन्नं फलानं अन्यतरं फलं पाटिकं घं दिठेव धम्मे अन्य सति वा अनागामिताति एकायनो वयं भिक्खवे मग्गु सत्तानं विशुद्धिया शोकपरिदेवानं समतिक्रमाय दुःखतोमनस्सानङ्गत्थङ्गमाय न्यायस्य अधिगमाय निब्राणस्य सच्छिकिर्याय यदिदं च सति पठानाति इतीयन्तं बुत्तम् इदमेतं पठिच्य बुत्तन्ति इदमवोच भगव अत्तमना ते भिखौ भगवतो भासितं अभिनन्दुन्ति महासति पठानसुत्तम्